Spine straight. Close your eyes. Take a deep breath in and exhale. Take a deep breath in and exhale. Take a deep breath in. Hold it there. Oh. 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 Om Shri Ganeshaya Namaha. Om Shri Saraswatyai Namaha. Om Shri Gurubhyo Namaha. Samasta Jana Kalyane Niratam Karunamayam Namami Chinmayam Devam Sadgurum Brahma Vidvaram Sadgurum Brahma Vidvaram Yo Antah Pravishya Mama Vachamimam Prasuptam Sanjeevayatyakhila Shakti Dharasvadhamna अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम् प्राणान्नमो भगवते पुरुषाय तुभ्यम् श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् पूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविता शाखां वन्दे वाल्मीकिकोकिलम् मनोजवं मारुततुल्यवेगम् जितेन्द्रियं बुद्धिमतां वरिष्ठम् वातात्मजं वानरयूथमुख्यम् श्रीरामदूतं शरणं प्रपद्ये चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनम्. Pranams to the Lord. Pranams to all the Mahatmas in tonight's Srimad Valmiki Ramayana session. We are still in Balkanda only. It's going to take some time to go to the next kanda. We have done 29 chapters so far, 29 sargas so far. Immediately we'll get into the 30th sarga, start away straight. I hope all of you are keeping the track and hopefully we can complete 30th, if possible, 31 also. And if too ambitious, we'll complete 32nd also is the plan, borrowing times here and there, the space and from Gita. Let's dive into. And those who want to volunteer, raise your hand so I know how many verses I can give to a person. Let us start. Athatrimshah sargaha. Okay. अथ त्रिंशः सर्गः अथ तौ देशकालज्ञौ अथ तौ देशकालज्ञौ राजपुत्रावरिन्दमौ राजपुत्रावरिन्दमौ देशे काले च वाक्यज्ञौ देशे काले च वाक्यज्ञौ अब्रूतां कौशिकं वचः अब्रूतां कौशिकौ वचः अथ तौ देशकालज्ञौ राजपुत्रावरिन्दमौ देशे काले च वाक्यज्ञौ अब्रुतां कौशिकं वचः. Yes. Over to you, Sajiji. Now the two princes, who knew what is appropriate at a particular time and place, and were also aware of the kind of words that should be spoken at a particular time and place, and who were capable of subduing the enemy, addressed the following words to Vishwamitra, a scion of Kusha. Kusha. Short quote. अथ तौ देशकालज्ञौ राजपुत्रावरिन्दमौ देशे काले च वाक्यज्ञौ अब्रूतां कौशिकं वचः भगवन् श्रोतुमिच्छावः भगवच्छ्रोतुमिच्छावः क्षमः प्रण भगवच्छ्रोतुमिच्छावः
Yeah, you had said that, yes. Yasmin kale nishacharau यस्मिन् काले निशाचरौ संरक्षणीयौ तौ ब्रूहि संरक्षणीयौ तौ ब्रूहि नातिवर्तेत तत्क्षणम् नातिवर्तेत तत्क्षणम् भगवत् श्रोतुमिच्छावः यस्मिन् काले निशाचरौ संरक्षणीयौ तौ ब्रूहि नातिवर्तेत तत्क्षणम्. O venerable sage, we both should like to hear at what particular moment of time the two augurs, Marichi and Subahu, have to be guarded against by us. That moment should not escape unnoticed. Nikhila ji, say the third and the fourth pada again. संरक्षणौ तौ ब्रूहि नातिवर्ते संरक्षणीयौ तौ ब्रूहि. sorry संरक्षणीयौ तौ ब्रूहि नातिवर्तेत तत्क्षणम्. Okay, तत्क्षणमध्ये sir. भगवन् श्रोतुम् इच्छावः यस्मिन् काले निशाचरौ संरक्षणीयौ तौ ब्रूहि नातिवर्तेत तत्क्षणम् एवं ब्रुवाणौ काकुत्स्थौ. एवं ब्रुवाणौ काकुत्स्थौ. That ye is happening, na? Evam. एवं No, एवं don't go so palatal. ए Ah. एवं ब्रुवाणौ काकुत्स्थौ परमाणौ युयुत्सया स्वरमाणौ युयुत्सया सर्वे ते मुनयः प्रीताः सर्वे ते मुनयः प्रीताः प्रशंसुर्नृपतात्मजौ प्रशंसुर्नृपतात्मजौ प्रशंसुर्नृपात्मजौ एवं ब्रुवाण sorry. प्रशंसुर्नृपात्मजौ. I said नृपतात्मजौ. Yeah, sorry. It was प्रशंसुर्नृपात्मजौ. प्रशंसुर्नृपात्मजौ एवं ब्रुवाणौ काकुत्स्थौ स्वरमाणौ युयुत्सया सर्वे ते मुनयः प्रीताः प्रशंसुर्नृपत प्रशंसुर. प्रशंसुर् प्रशंसुर्नृपात्मजौ. Full of delight, all those hermits who were present there on that occasion applauded the two princes, descended in the line of Kakustha, who spoke as aforesaid, impatient because of their eagerness to fight with the demons. एवं ब्रुवाणौ काकुत्स्थौ त्वरमाणौ युयुत्सया सर्वे ते मुनयः प्रीताः प्रशंसुर्नृपात्मजौ अद्य प्रभृति षड्रात्रम् अद्य प्रभृति षड्रात्रम् प्रभृति अद्य प्रभृति षड्रात्रम् रक्षतां राघवौ युवाम् रक्षतां राघवौ युवाम् दीक्षाङ्गतो ह्येष मुनिः दीक्षाङ्गतो ह्येष मुनिः मौनित्वं च गमिष्यति मौनित्वं च गमिष्यति अद्य प्रभृति षड्रात्रम् रक्षतां राघवौ युवाम् दीक्षाङ्गते ह्येष मुनिः मौनित्वं च गमिष्यति. They replied on behalf of the Rishi, from this day onward, keep you vigil for 6 days and nights continuously, O scions of Raghu. We tell you this because this sage Vishwamitra has already gone through the rite of consecration and will observe strict silence all these days, as he is doing even now. अद्य प्रभृति षड्रात्रं रक्षतां राघवौ युवान् दीक्षाङ्गतो ह्येष मुनिः मौनित्वं च गमिष्यति तौ तु तद्वचनं श्रुत्वा राजपुत्रौ यशस्विनौ अनिद्रं षडहोरात्रम् तपोवनमरक्षताम् तौ तु तद्वचनं श्रुत्वा राजपुत्रौ यशस्विनौ अनिद्रौ षडहोरात्रम्
तपोवनमरक्षताम् Hearing the, तपोवनमर sorry, yeah, please. you can say the full thing. तपोवनमरक्षताम्. Hearing the aforesaid answer made by the hermits, the two illustrious princes, for their part, guarded the grove, hallowed by austerities, for 6 days and nights continuously, without even a wink of sleep. तौ तु तद्वचनं श्रुत्वा राजपुत्रौ यशस्विनौ अनिद्रं षडहोरात्रं तपोवनमरक्षताम् उपासाञ्चक्रतुर्वीरौ उपासाञ्चक्रतुर्वीरौ यत्तौ परमधन्विनौ रक्षतुर्मुनिवरम् विश्वामित्रमरिन्दमौ उपासाञ्चक्रतुर्वीरौ यत्तौ परमधन्विनौ रक्षतुर्मुनिवरम् विश्वामित्रमरिन्दमौ. Full of vigilance and armed with exquisite bows, the two heroes, capable as they were of subduing the enemy, kept by the side of Vishwamitra, the foremost of sages, and guarded him as well as his sacrifice. उपासाञ्चक्रतुर्वीरौ यत्तौ परमधन्विनौ ररक्षतुर्मुनिवरं विश्वामित्रमरिन्दमौ अथ काले गते तस्मिन्. You want higher? षष्ठे हनितदागते सौमित्रिमब्रवीद् रामः यत्तो भव समाहितः. अथ काले गते तस्मिन् षष्ठे हनितदागते सौमित्रिमब्रवीद् रामः यतो भव समाहितः. Now, as time rolled on, 5 days had elapsed, and the 6th day, the most important, on which the soma juice is extracted, arrived. Sri Rama said to Lakshmana, "Be prepared for a tussle and be vigilant." काले गते तस्मिन् षष्ठे हनितदागते सौमित्रिमब्रवीद् रामः यत्तो भव समाहितः. रामस्यैवं ब्रुवाणस्य त्वरितस्य युयुत्सया प्रज्ज्वाल ततो वेदिः सोपाध्याय पुरोहिता रामस्वैवं ब्रुवाणस्य त्वरितस्य युयुत्सया प्रज्ज्वाल ततो वेदिः सोपाध्याय पुरोहिता. Even as Sri Rama, who was impatient because of his eagerness to fight with the Rakshasas, spoke as aforesaid, the fire at the sacrificial altar at once blazed forth in the presence of the Brahma, the superintending priest, with Vishwamitra, and the other priests officiating at the sacrifice. रामस्यैवं ब्रुवाणस्य त्वरितस्य युयुत्सया प्रज्ज्वाल ततो वेदिः सोपाध्याय पुरोहिता सदर्भचमससृक्त्वा ससमित् कुसुमोच्चया विश्वामित्रेण सहिता वेदिर्जज्वाल सत्विजा सदर्भचमससृक्का ससमित्
ससमित् कुसुमोच्छया विश्वामित्रेण सहिता वेदिर्ज्वल सत्विजा वेदिर्जज्वाल. वेदिर्ज्वाल सत्विजा. The fire at the altar, which was distinguished by the presence of the sacred kusha grass, a chamasa, a wooden vessel generally of a square shape and furnished with a handle, used as sacrifices for drinking the soma juice, a thruk, a sort of large wooden ladle used for pouring clarified butter on a sacrificial fire and properly made of palacha or khadira wood and about as long as an arm, with a receptacle at the end of the size of a hand, pieces of firewood, and heaps of flowers for decoration and worship, and was surrounded by Vishwamitra and the other priests, blazed forth all of a sudden, heralding the onslaught of the Rakshasas. तदर्भचमससृक्का ससमित्कुसुमोच्चया विश्वामित्रेण सहिता वेदिर्जज्वालसर्त्विजा मन्त्रवच्च यथा न्यायम् मन्त्रवच्च यथा न्यायम् यज्ञोऽसौ सम्प्रवर्तते यज्ञोऽसौ सम्प्रवर्तते आकाशे च महान् शब्दः आकाशे च महान् शब्दः प्रादुरासीत् भयानकः प्रादुरासीत् भयानकः मन्त्रवच्च यथा न्यायम् यज्ञोऽसौ सम्प्रवर्तते आकाशे च महात् शब्दः प्रादुरासीत् भयानकः. The sacrificial performance in question duly proceeded, accompanied by the recitation of sacred texts, and presently there arose a loud and fearful clamor in the sky. मन्त्रवच्च यथा न्यायम् यज्ञोऽसौ सम्प्रवर्तते आकाशे च महान् शब्दः प्रादुरासीत् भयानकः आवार्य गगनं मेघः आवार्य गगनं मेघः यथा प्रावृषि दृश्यते यथा प्रावृषि दृश्यते तथा मायां विकुर्वाणौ तथा मायां विकुर्वाणौ राक्षसावभ्यधावताम् राक्षसामभ्यधावताम् राक्षसामल राक्षसौ राक्षसावभ्यधावताम् मारीचश्च सुबाहुश्च मारीचश्च सुबाहुश्च तयोरनुचरास्तथा तयोरनुचरास्तथा आगम्य भीमसङ्काशा आगम्य भीमसङ्काशा. Sankasha. I'm doubting for a visarga over here. I'll think and tell. रुधिरौघानवासृजन् रुधिरौघानवासृजन् आवार्य गगनं मेघः यथा प्रावृषि दृश्यते तथा मायां विकुर्वाणौ राक्षसावभ्यधावताम् मारीचश्च सुबाहुश्च तयोरनुचरास्तथा आगम्य भीमसङ्काशा रुधिरौघानवासृजन्. Just as a cloud appears during the monsoon, enveloping the sky, the two Rakshasas, Marichi and Subahu, swooped down upon the sacrificial altar, spreading their maya. They, as well as their followers of terrible aspect, presently arrived and rained torrents of blood as well as of flesh, pus, and so on. I'm not able to say a place if there is a visarga or not. I'm having a doubt. I'll see and then let you know. But we'll do without visarga for now. आवार्य गगनं मेघः यथा प्रावृषि दृश्यते तथा मायां विकुर्वाणौ राक्षसावभ्यधावताम् मारीचश्च सुबाहुश्च तयोरनुचरास्तथा आगम्य भीमसङ्काशाः.
रुधिरौघानवासृजन्. We will do visarga over there. Huh? Agamya bhima sankashaha रुधिरौघानवासृजन्. Sometimes so tricky. Next. तान्तेन रुधिरौघेण तान्तेन रुधिरौघेण वेदीं वीक्ष समुक्षिताम्. वेदीं वीक्ष समुक्षिताम् सहसाभिधृतो रामः. सहसाभिधृतो रामः धृतो दल्पप्राण. सहसाभिधृतो रामः तानपश्यत्ततो दिवि. तानपश्यत्ततो दिवि तान्तेन रुधिरौघेण वेदीं वीक्ष समुक्षिताम् सहसाभिधृतो रामः तानपश्यत्ततो दिवि. Thank you, Nikhilaji. Clearly perceiving the altar in question drenched with that shower of blood, Sri Rama ran forth at once to discover the cause and presently beheld the augurs in the air. तान्तेन रुधिरौघेण वेदीं वीक्ष समुक्षिताम् सहसाभिधृतो. भिधृतो इस् अ द्वित्वः. सहसाभिधृतो रामः तानपश्यत्ततो दिवि. सचिन्जी continue. तावापतन्तौ सहसा. तावापतन्तौ सहसा दृष्ट्वा राजीवलोचनः. दृष्ट्वा राजीवलोचनः लक्ष्मणं त्वभिसम्प्रेक्ष्य. लक्ष्मणं त्वभिसम्प्रेक्ष्य रामो वचनमब्रवीत्. रामो वचनमब्रवीत्. तावापतन्तौ सहसा दृष्ट्वा राजीवलोचनः लक्ष्मणं त्वभिसम्प्रेक्ष्य रामो वचनमब्रवीत्. Seeing the two Rakshasas rushing headlong towards him, the lotus-eyed Rama, for his part, gazed at Lakshmana and spoke the following words to him. तावापतन्तौ सहसा दृष्ट्वा राजीवलोचनः लक्ष्मणं त्वभिसम्प्रेक्ष्य रामो वचनमब्रवीत्. पश्य लक्ष्मण दुर्वृत्तान्. पश्य लक्ष्मण दुर्वृत्तान् राक्षसान् पिशिताशनान्. राक्षसान् पिशिताशनान् मानवास्त्र समाधूतान्. मानवास्त्रसमाधूतान् अनिलेन यथा घनान्. अनिलेन यथा घनान् करिष्यामि न संदेहः. करिष्यामि न सन्देहः. नोत्सहे हन्तुमीदृशान्. नोत्सहे हन्तुमीदृशान् इत्युक्त्वा वचनौ रामः. इत्युक्त्वा वचनौ रामः चापे सन्धाय वेगवान्. चापे सन्धाय वेगवान् मानवं परमोदारम् अस्त्रं परमभास्वरम् विक्षेप परमक्रुद्धः मारीचोरसि राघवः पश्य लक्ष्मण दुर्वृत्तान् राक्षसान् पिशिताशनान् मानवास्त्रसमाधूतान् अनिलेन यथा घनान् करिष्यामि न सन्देहः नोत्सहे हन्तुमीदृशान् इत्युक्त्वा वचनौ रामः चापे सन्धाय वेगवान् मानवं परमोदारम् अस्त्रं परमभास्वरम् चिक्षेप परमक्रुद्धः मारीचोरसि राघवः. Look here, O Lakshmana, I shall scatter the wicked Rakshasas that feed on raw flesh by means of the Manavastra, the missile presided over by
Swayambhuva Manu, as clouds are dispersed by the wind. There is no doubt about it. I do not feel inclined to kill them, as they are destined to survive for some more years. Having made this observation, Sri Rama, a scion of Raghu, who was full of agility, put to his bow the most excellent and supremely effulgent missile presided over by Manu, and hurled it most angrily at the breast of Maricha. पश्य लक्ष्मण दुर्वृत्तान् राक्षसान् पिशिताशनान् मानवास्त्र समाधूतान् अनिलेन यथा घनान् करिष्यामि न सन्देहः नोत्सहे हन्तुमीदृशान् इत्युक्त्वा वचनौ रामः चापे सन्धाय वेगवान् मानवं परमोदारम् अस्त्रं परमभास्वरं चिक्षेप परमक्रुद्धः मारीचोरसि राघवः सतेन परमास्त्रेण. You can unmute yourself. सतेन परमास्त्रेण मानवेन समाहतः मानवेन समाहतः सम्पूर्णं योजनशतम् क्षिप्तः सागरसम्प्लवे सतेन परमास्त्रेण मानवेन समाहतः सम्पूर्णं योजनशतम् क्षिप्तः सागरसम्प्लवे. Forcibly hit with that highly excellent missile presided over by Manu, the auger was flung in mid-ocean, a distance of full 100 yojanas or 800 miles. सतेन परमास्त्रेण मानवेन समाहतः सम्पूर्णं योजनशतं क्षिप्तः सागरसम्प्लवे विचेतनं निघूर्णन्तम् शीतेषु बलपीडितम् निरस्तं दृश्यमारीचम् रामो लक्ष्मणमब्रवीत् पश्य लक्ष्मणशीतेषु मानवं मनुसंहितम् मोहयित्वा नयत्येनम् न च प्राणैर्वियुज्यते विचेतनं निर्घूर्णन्तम् विचेतनं निघूर्णन्तम् शीतेषु बलपीडितं निरस्तं दृश्यमारीचम् रामो लक्ष्मणमब्रवीत् पश्य लक्ष्मणशीतेषु मानवं मनुसंहितं मोहयित्वा नयत्येनं न च प्राणैर्वियुज्यते Seeing Maricha thrown away, reeling and struck senseless by the force of Shiteshu, the missile presided over by Manu, Sri Rama said to Lakshmana, "Behold, O Lakshmana, the power of Shiteshu, the missile presided over and tried by Manu. It has removed the demon to such a long distance, having rendered him senseless. Still the fellow has not been deprived of his life." विचेतनं निघूर्णन्तं शीतेषु बलपीडितं निरस्तं दृश्यमारीचं रामो लक्ष्मणमब्रवीत् पश्य लक्ष्मणशीतेषु मानवं मनुसंहितं मोहयित्वा नयत्येनं न च प्राणैर्वियुज्यते इमानपि वधिष्यामि. Because you said one more extra. निर्घृणान् दुष्टचारिणः
राक्षसान् पापकर्मस्थान् राक्षसान् पापकर्मस्थान् यज्ञग्धान् रुधिराशनान् यज्ञघ्नान् रुधिराशनान् इमानपि वधिष्यामि निर्घणान् दुष्टचारिणः राक्षसान् पापकर्मस्थान् यज्ञघ्नान् रुधिराशनान् I shall get rid of the other blood-sucking Rakshasas too, who are merciless and wicked, are given to sinful deeds and interfere with the performance of sacrifices. इमानपि वधिष्यामि निर्घृणान् दुष्टचारिणः राक्षसान् पापकर्मस्थान् यज्ञग्धान् रुधिराशनान् इत्युक्त्वा लक्ष्मणं चाशु इत्युक्त्वा लक्ष्मणं चाशु राघवन् दर्शयन्निव विगृह्य सुमहच्चास्त्रम् विगृह्य सुमहच्चास्त्रम् अस्त्र आग्नेयं रघुनन्दनः सुबाहुरसि चिक्षेप सविद्धः प्राप तद्भुवि शेषान् वायव्यमादाय निजघान महायशाः राघवः परमोदारः मुनीनां मुदमावहन् इत्युक्त्वा लक्ष्मणं चाशु लाघवं दर्शयन्निव विगृह्य सुमहच्चास्त्रम् आग्नेयं रघुनन्दनः सुबाहुरसि चिक्षेप सविद्धः प्राप तद्भुवि शेषान् वायव्यमादाय निजघान महायशाः राघवः परमोदारः मुनीनां मुदमावहन्. Having spoken to Lakshmana as aforesaid and showing his agility as it were, Sri Rama, a scion of Raghu, quickly invoked the most excellent missile presided over by the god of fire and hurled it at the breast of Subahu, and pierced by it, the latter fell dead on the ground. Invoking the missile presided over by the wind god, the highly illustrious and extremely large-hearted Sri Rama threw away the rest at a distance, bringing joy thereby to all the sages. इत्युक्त्वा लक्ष्मणं चाशु लाघवं दर्शयन्निव विगृह्य सुमहच्चास्त्रम् आग्नेयं रघुनन्दनः सुबाहुरसि चिक्षेप सविद्धः प्राप तद्भुवि शेषान् वायव्यमादाय निजघान महायशाः राघवः परमोदारः मुनीनामुदमावहन् सहत्वा राक्षसान् सर्वान् यज्ञघ्नान् रघुनन्दनः ऋषिभिः पूजितस्तत्र यथेन्द्रो विजये पुरा सहत्वा राक्षसान् सर्वान् यज्ञघ्नान् रघुनन्दनः ऋषिभिः पूजितस्तत्र यथेन्द्रो विजये पुरा. Having got rid in this way of all the Rakshasas that interfered with the performance of sacrifices, Sri Rama was honored in that holy retreat by the Rishis, even as Indra was felicitated in the past on his victory scored over demons. सहत्वा राक्षसान् सर्वान् यज्ञघ्नान् रघुनन्दनः ऋषिभिः पूजितस्तत्र यथेन्द्रो विजये पुरा. अथ यज्ञे समाप्ते तु
अथ यज्ञे समाप्ते तु विश्वामित्रो महामुनिः विश्वामित्रो महामुनिः निरीतिकादिशो दृष्ट्वा निरीतिकादिशो दृष्ट्वा काकुत्स्थमिदमब्रवीत्। काकुत्स्थमिदमब्रवीत्। Continue. कृतार्थोऽस्मि महाबाहो कृतार्थोऽस्मि महाबाहो कृतं गुरुवचस्त्वया कृतं गुरुवचस्त्वया सिद्धाश्रममिदं सत्यम् सिद्धाश्रममिदं सत्यम् कृतं वीरमहायशः। कृतं वीरमहायशः। स हि रामं प्रशस्यैवम् स हि रामं प्रशस्यैवम् स हि रामं प्रशस्यैवम् स हि रामं प्रशस्यैवम् ताभ्यां सन्ध्यामुपागमत्। ताभ्यां सन्ध्यामुपागमत्। ॐ तत्सत् ॐ तत्सत्। इत्यार्षे श्रीमद् रामायणे इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये वाल्मीकीये आदिकाव्ये बालकाण्डे 30 सर्गः। हरि ओम् तत्सत्। बालकाण्डे 30 सर्गः। हरि ओम् तत्सत्। अथ यज्ञे समाप्ते तु विश्वामित्रो महामुनिः निरीतिकादिशो दृष्ट्वा काकुत्स्थमिदमब्रवीत्। कृतार्थोऽस्मि महाबाहो कृतं गुरुवचस्त्वया सिद्धाश्रममिदं सत्यं कृतं वीरमहायशः। स हि रामं प्रशस्यैवं ताभ्यां सन्ध्यामुपागमत्। ॐ तत्सत्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 30 सर्गः। हरि ओम् तत्सत्। The sacrificial proceedings having been brought to a close, the great sage Vishwamitra, for his part, forthwith spoke to Sri Rama as follows on seeing the quarters rid of all pests. I stand accomplished of my purpose, O mighty armed and highly illustrious hero, in that the bidding of your preceptor has been carried out by you. Nay, the name of this Siddhashrama too has been justified. Having applauded Sri Rama as aforesaid, he offered prayers to the evening twilight along with the two brothers. Thus ends Canto 30 in the Balakanda of the glorious Ramayana of Valmiki, the work of a rishi and the oldest epic. अथ यज्ञे समाप्ते तु विश्वामित्रो महामुनिः निरीतिकादिशो दृष्ट्वा काकुत्स्थमिदमब्रवीत्। कृतार्थोऽस्मि महाबाहो कृतं गुरुवचस्त्वया सिद्धाश्रममिदं सत्यं कृतं वीरमहायशः। स हि रामं प्रशस्यैवं ताभ्यां सन्ध्यामुपागमत्। ॐ तत्सत्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 30 सर्गः। हरि ओम् तत्सत्। Shri Sitaramachandra Arpanastu. With his grace, we have completed. Let's dive into the 31st Sarga, Padmaji. Let's do it. Complete it. You will do up till 12 verses, and Lataji will do the next 12 verses to complete the chapter. अथैकत्रिंशः सर्गः. ओके. अथ तां रजनीं तत्र कृतार्थौ रामलक्ष्मणौ उषतुर्मुदितौ वीरौ प्रहृष्टेनान्तरात्मना अथ तां रजनीं तत्र कृतार्थौ रामलक्ष्मणौ उषतुर्मुदितौ वीरौ प्रहृष्टेनान्तरात्मना. Delighted on having accomplished their purpose in the shape of protecting the sacrifice of Vishwamitra, the two heroes, Sri Rama and Lakshmana,
then spent that night with a most cheerful mind in the sacrificial hall of Vishwamitra at Siddhashrama itself. अथतां रजनीं तत्र कृतार्थौ रामलक्ष्मणौ उषतुर्मुदितौ वीरौ प्रहृष्टेनान्तरात्मना प्रभातायां तु शर्वर्याम् प्रभातायान्तु शर्वर्याम् कृतपौर्वान् हि कक्रियौ कृतपौर्वान् हित कृतपौर्वान् हिकक्रियौ वेरी गुड विश्वामित्रं ऋषींश्चान्यान् विश्वामित्रमृषींश्चान्यान् सहितावभिजग्मतुः सहितावभिजग्मतुः प्रभातायान्तु शर्वर्याम् कृतपौर्वान् हिकक्रियौ विश्वामित्रमृषींश्चान्यान् सहितावभिजग्मतुः. Having finished their morning duties at the close of night, the two brothers, for their part, sought together Vishwamitra and the other rishis. प्रभातायान्तु शर्वर्यां कृतपौर्वान् हि कक्रियौ विश्वामित्रं ऋषींश्चान्यान् सहितावभिजग्मतुः अभिवाद्य मुनिश्रेष्ठम् अभिवाद्य मुनिश्रेष्ठम् ज्वलन्तमिव पावकम् ज्वलन्तमिव पावकम् ऊचतुः परमोदारम् ऊचतुः परमोदारम् वाक्यं मधुरभाषिणौ वाक्यं मधुरभाषिणौ अभिवाद्य मुनिश्रेष्ठम् ज्वलन्तमिव पावकम् ऊचतुः परमोदारम् वाक्यं मधुरभाषिणौ. Greeting Vishwamitra, the foremost of sages, who shone as a blazing fire, the two sweet-tongued brothers made the following highly noble submission. अभिवाद्य मुनिश्रेष्ठं ज्वलन्तमिव पावकम् ऊचतुः परमोदारम् वाक्यं मधुरभाषिणौ इमौ स्म मुनिशार्दूल इमौ स्म मुनिशार्दूल किङ्करौ समुपागतौ किङ्करौ समुपागतौ आज्ञापय मुनिश्रेष्ठ आज्ञापय मुनिश्रेष्ठ शासनं करवावकिम् शासनं करवावकिम् शासन शास शासनं करवावकिम् इमौ स्म मुनिशार्दूल किङ्करौ समुपागतौ आज्ञापय मुनिश्रेष्ठ शासनं करवावकिम्. Here are we, your servants, present before you, O tiger among hermits. Tell us, O jewel among sages, what injunction of yours we should carry out. इमौ स्म मुनिशार्दूल किङ्करौ समुपागतौ आज्ञापय मुनिश्रेष्ठ शासनं करवावकिम् एवमुक्ते तयोर्वाक्ये एवमुक्ते तयोर्वाक्ये सर्व एव महर्षयः सर्व एव महर्षयः विश्वामित्रं पुरस्कृत्य विश्वामित्रं पुरस्कृत्य रामं वचनमब्रुवन् रामौ वचनमब्रुवन् एवमुक्ते तयोर्वाक्ये सर्व एव महर्षयः विश्वामित्रं पुरस्कृत्य रामौ वचनमब्रुवन्. At the aforesaid submission of the two brothers, all the great rishis present there made the following reply to Sri Rama with the permission of Vishwamitra. एवमुक्ते तयोर्वाक्ये सर्व एव महर्षयः विश्वामित्रं पुरस्कृत्य रामं वचनमब्रुवन् मैथिलस्य नरश्रेष्ठ मैथिलस्य नरश्रेष्ठ जनकस्य भविष्यति जनकस्य भविष्यति यज्ञः परमधर्मिष्ठः यज्ञः परमधर्मिष्ठः
तत्र यास्यामहे वयम् तत्र यास्यामहे वयम् मैथिलस्य नरश्रेष्ठः जनकस्य भविष्यति यज्ञः परमधर्मिष्ठः तत्र यास्यामहे वयम् A most pious sacrifice is going to be performed, O jewel among men, by Janaka, the king of Mithila. We shall repair to that place. मैथिलस्य नरश्रेष्ठ जनकस्य भविष्यति यज्ञः परमधर्मिष्ठः तत्र यास्यामहे वयम् त्वञ्चैव नरशार्दूल त्वञ्चैव नरशार्दूल सहास्माभिर्गमिष्यसि सहस्माभिर्गमिष्यति सहास्माभिर्गमिष्यसि अद्भुतं च धनुरत्नम् अद्भुतं च धनुरत्नम् तत्र त्वं द्रष्टुमर्हसि तत्र त्वं द्रष्टुमर्हसि त्वञ्चैव नरशार्दूल त्वञ्चैव नरशार्दूल सहास्माभिर्गमिष्यसि अद्भुतं च न धनुरत्नम् तत्र त्वं द्रष्टुमर्हसि तत्र त्वं is advitva. You too must accompany us. Sorry. You too must accompany us, O tiger among men. Nay, there you ought to see a marvelous jewel among bows. त्वञ्चैव नरशार्दूल सहास्माभिर्गमिष्यसि अद्भुतं च धनुरत्नम् तत्र त्वं द्रष्टुमर्हसि तद्धि पूर्वं तद्धि is also द्वित्वा तद्धि पूर्वं नरश्रेष्ठ तद्धि पूर्वं नरश्रेष्ठ दत्तं सदसि दैवतैः दत्तं सदसि दैवतैः अप्रमेय बलं घोरम् अप्रमेय बलं घोरम् मखे परमभास्वरम् मखे परमभास्वरम् तद्धि पूर्वं तद्धि पूर्वं नरश्रेष्ठ दत्तं सदसि दैवतैः अप्रमेय बलं घोरम् मखे परमभास्वरम्. Good. Aprameya is also Dvitva. The bow, which is so terrible and supremely effulgent, and whose strength cannot be estimated, was actually presented in the former times, O jewel among men, to a former king of Mithila, Devarata by name, in a sacrificial assembly by the gods, who had got it in their turn from Lord Shiva. तद्धि पूर्वं नरश्रेष्ठ दत्तं सदसि दैवतैः अप्रमेय बलं घोरं मखे परमभास्वरं नास्य देवा न गन्धर्वाः नास्य देवा न गन्धर्वाः विसर्गा टु प्रोवैड् नासुरा न च राक्षसाः नासुरा न च राक्षसाः कर्तुमारोपणं शक्ताः कर्तुमारोपणं शक्ताः न कथञ्चन मानुषाः न कथञ्चन मानुषाः नास्य देवा न गन्धर्वाः नासुरा न च राक्षसाः कर्तुमारोपणं शक्ताः न कथञ्चन मानुषाः. Neither gods nor Gandharvas, nor demons, nor augurs are able to bend it, much less human beings. नास्य देवा न गन्धर्वाः नासुरा न च राक्षसाः कर्तुमारोपणं शक्ताः न कथञ्चन मानुषाः धनुषस्तस्य वीर्यं हि धनुषस्तस्य वीर्यं हि धनु
धनुषस्तस्य Not no, वीर्यं my हि dear. Not no. No, dhanu. Dental, न. धनुषस्तस्य वीर्यं हि जिज्ञासन्तो महीक्षितः जिज्ञासन्तो महीक्षितः न शेकुरारोपयितुम् न शेकुरारोपयितुम् यितुम् न न शेकुरारोपयितुम् राजपुत्रा महाबलाः राजपुत्रा महाबलाः धनुषस्तस्य वीर्यं हि जिज्ञासन्तो महीक्षितः न शेकुरारोपयितुम् राजापुत्रा महाबलाः राजा अल्ल राजपुत्र राजपुत्रा महाबलाः Eager to gauge its strength, even very mighty kings and princes failed to bend it. धनुषस्तस्य वीर्यं हि जिज्ञासन्तो महीक्षितः न शेकुरारोपयितुम् राजपुत्रा महाबलाः. Do both together, 11th and 12th. तद्धनुर्नरशार्दूल तद्धनुर्नरशार्दूल मैथिलस्य महात्मनः मैथिलस्य महात्मनः तत्र द्रक्ष्यसि द्वित्वा त इज अ द्वित्वा त्र इज अ द्वित्वा त्र इज अ द्वित्वा तत्र द्रक्ष्यसि काकुत्स्थ तत्र द्रक्ष्यसि काकुत्स्थ यज्ञं च परमाद्भुतम् यज्ञं च परमाद्भुतम् तद्धि यज्ञफलं तेन तद्धि यज्ञफलं तेन मैथिलेनोत्तमं धनुः मैथिलेनोत्तमं धनुः याचितं नरशार्दूल याचितं नरशार्दूल सुनाभं सर्वदैवतैः सुनाभं सर्वदैवतैः तत्र धनुर्नरशार्दूल मैथिलस्य महात्मनः धनुर् my dear तत्र Tra is धनुर्नरशार्दूल not there, no? Tra is not there. Tadhanur. तद्धनुर्नरशार्दूल मैथिलस्य महात्मनः तत्र द्रक्ष्यासि काकुत्स्थः Tatra drakshasi. Tatra drakshasi. All three dvitvas back to back. तत्र द्रक्ष्यसि काकुत्स्थ यज्ञं च परमाद्भुतम् तद्धि यज्ञफलं तेन मैथिलेनोत्तमं धनुः याचितं नरशार्दूल सुनाभं सर्वदैवतैः. There, O Rama, you will be able to see that bow of the high-souled king of Mithila, as well as his most wonderful sacrifice, O tiger among men. That excellent bow, well formed at the center, where it is held by the fist, was indeed solicited by the aforesaid king of Mithila as a reward for the sacrifice and gifted as such by all gods. तद्धनुर्नरशार्दूल मैथिलस्य महात्मनः तत्र द्रक्ष्यसि काकुत्स्थ यज्ञं च परमाद्भुतम् तद्धि यज्ञफलं तेन मैथिलेनोत्तमं धनुः याचितं नरशार्दूल सुनाभं सर्वदैवतैः. That's it. आयागभूतं नृपतेः आयागभूतं नृपतेः नृपतेः तस्य वेश्मनि राघव अर्चितं विविधैर्गन्धैः. 'अर्चितं विविधैर्गन्धैः
धूपैश्चागुरुगन्धिभिः धूपैश्चागुरुगन्धिभिः आयागभूतं नृपतेः तस्य वेश्मनि राघव अर्चितं विविधैर्गन्धैः धूपैश्चागुरुगन्धिभिः Worshipped with sandal pastes of various kinds and incenses emitting the smell of aloe wood, it stands enshrined in the palace of that king as an object of worship, O scion of Raghu. आयागभूतं नृपतेः तस्य वेश्मनि राघव अर्चितं विविधैर्गन्धैः धूपैश्चागुरुगन्धिभिः एवमुक्त्वा मुनिवरः एवमुक्त्वा मुनिवरः प्रस्थानमकरोत् तदा प्रस्थानमकरोत् तदा सर्षिसङ्घः सकाकुत्स्थः. Provide the visarga. सर्षिसङ्घः सकाकुत्स्थः आमन्त्र्य वनदेवताः आमन्त्र्य वनदेवताः एवमुक्त्वा मुनिवरः प्रस्थानमकरोत् तदा सर्षिसङ्घः सकाकुत्स्थः आमन्त्र्य वनदेवताः. Saying so, Vishwamitra, the foremost of sages, presently set out on the journey, accompanied by a host of rishis, as well as Sri Rama and Lakshmana, the two scions of Kakustha, taking leave of the sylvan deities in the following words. एवमुक्त्वा मुनिवरः प्रस्थानमकरोत् तदा सर्षिसङ्घः सकाकुत्स्थः आमन्त्र्य वनदेवताः स्वस्ति वोस्तु गमिष्यामि स्वस्ति वोस्तु गमिष्यामि सिद्धः सिद्धाश्रमादहम् सिद्धः सिद्धाश्रमादहम् उत्तरे जाह्नवी तीरे उत्तरे जाह्नवी तीरे हिमवन्तं शिलोच्चयम् स्वस्ति वोस्तु गमिष्यामि सिद्धः सिद्धाश्रमादहम् उत्तरे जाह्नवी तीरे हिमवन्तं शिलोच्चयम्. May good betide you all. Accomplished of purpose, I shall proceed from Siddhashrama to the Himalaya mountain on the northern bank of the holy Ganga. स्वस्ति वोस्तु गमिष्यामि सिद्धः सिद्धाश्रमादहम् उत्तरे जाह्नवी तीरे हिमवन्तं शिलोच्चयम् इत्युक्त्वा मुनिशार्दूलः कौशिकः सतपोधनः उत्तरान् दिशमुद्दिश्य प्रस्थातुमुपचक्रमे इत्युक्त्वा मुनिशार्दूलः कौशिकः सतपोधनः उत्तरान् दिशमुद्दिश्य प्रस्थातुमुपचक्रमे. Having observed thus, the celebrated sage Vishwamitra, a scion of Kusha, a tiger among hermits and rich in asceticism, made ready to depart in a northerly direction. इत्युक्त्वा मुनिशार्दूलः कौशिकः सतपोधनः उत्तरान् दिशमुद्दिश्य प्रस्थातुमुपचक्रमे तं व्रजन्तं मुनिवरम् अन्वगादनुसारिणाम् शकटीशतमात्रन्तु प्रयाणे ब्रह्मवादिनाम् तं व्रजन्तं मुनिवरम् अन्वगादनुसारिणाम् शकटीशतमात्रन्तु प्रयाणे ब्रह्मवादिनाम्. No less than 100 carts full of load, consisting mostly of requisites of a sacrifice, belonging to his followers, who were all exponents of the Vedas,
accompanied Vishwamitra, the foremost of sages, as he proceeded on his journey. संव्रजन्तं मुनिवरम् अन्वगादनुसारिणां शकटीशतमात्रं तु प्रयाणे ब्रह्मवादिनां मृगपक्षिगणाश्चैव मृगपक्षिगणाश्चैव सिद्धाश्रमनिवासिनः सिद्धाश्रमनिवासिनः अनुजग्मुर्महात्मानम् विश्वामित्रं तपोधनम् मृगपक्षिगणाश्चैव सिद्धाश्रमनिवासिनः अनुजग्मुर्महात्मानम् विश्वामित्रं तपोधनम्. Even herds of beasts and flocks of birds dwelling in the Siddhashrama followed the high-souled Vishwamitra, whose only wealth was his asceticism. मृगपक्षिगणाश्चैव सिद्धाश्रमनिवासिनः अनुजग्मुर्महात्मानं विश्वामित्रं तपोधनम्. And we will go till the end. निवर्तयामास ततः सर्षिसङ्घः सपक्षिणः ते गत्वा दूरमध्वानम् लम्बमाने दिवाकरे वासञ्चक्रुर्मुनिगणाः शोणाकूले समाहिताः ते स्तङ्गते दिनकरे स्नात्वा हुतहुताशनाः विश्वामित्रं पुरस्कृत्य निषेदुरमितौजसः रामोऽपि सह सौमित्रिः मुनींस्तानभिपूज्य च अग्रतो निशसादाथ विश्वामित्रस्य धीमतः अथ रामो महातेजा there's no visarga विश्वामित्रं तपोधनम् पप्रच्छ मुनिशार्दूलम् पप्रच्छ was ditva कौतूहलसमन्वितम् भगवन् कोऽन्वयन् देशः समृद्धवनशोभितः श्रोतुमिच्छामि भद्रन्ते वक्तुमर्हसि तत्त्वतः नोदितो रामवाक्येन कथयामास सुव्रतः तस्य देशस्य निखिलम् ऋषिमध्ये महातपाः निवर्तय ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये
बालकाण्डे 31 सर्गः हरि ओम् तत्सत् बालकाण्डे एकत्रिंशः सर्गः हरि ओम् तत्सत् निवर्तयामास ततः सर्षिसङ्घः सपक्षिणः ते गत्वा दूरमध्वानं लम्बमाने दिवाकरे वासञ्चक्रुर्मुनिगणाः शोणाकुले समाहिताः ते स्तङ्गते दिनकरे स्नात्वा हुतहुताशनाः विश्वामित्रं पुरस्कृत्य निषेदुरमितौजसः रामोऽपि सह सौमित्रिः मुनीं स्थानभिपूज्य च अग्रतो निषसादाथ विश्वामित्रस्य धीमतः अथ रामो महातेजा विश्वामित्रं तपोधनं पप्रच्छत् मुनिशार्दूलम् कौतूहलसमन्वितं भगवन् कोऽन्वयं देशः समृद्धवनशोभितः श्रोतुमिच्छामि भद्रन्ते वक्तुमर्हसि तत्त्वतः नोदितो रामवाक्येन कथयामास सुव्रतः तस्य देशस्य निखिलं ऋषि मध्ये महातपाः ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकिये There are Vishwamitra by the host to return. Having covered along the hosts of hermits accompanying Vishwamitra convoked their journey on the bank of the Sona. Having bathed in the river and having worshipped the sacred fire when the sun had set, the sages, who were all possessed of immense glory, sat down, placing Vishwamitra at their head. Paying their homage to the aforesaid sages and greeting them all, Sri Rama too, accompanied by Lakshmana, presently sat down facing the wise Vishwamitra. Now Sri Rama, who was possessed of exceptional glory, asked Vishwamitra, a tiger among sages, whose only wealth was his asceticism, with great curiosity as follows. What land could this possibly be, graced with a thriving forest, O venerable sir? I wish to hear of it. Be pleased to tell me accurately about it. God bless you. Prompted by the aforesaid question of Sri Rama, the great ascetic Vishwamitra of noble vows proceeded to speak elaborately about that land in the midst of the seers accompanying him. Thus ends Canto 31 in the Balakanda of the glorious Ramayana of Valmiki, the work of a rishi and the oldest epic. Thank you, Sanjeevji. Thank you, Lataji. I couldn't thank you because I was out of connection, so I didn't hear your last portion. But thank you. Chanting was excellent. निवर्तयामास ततः सर्षिसङ्घः सपक्षिणः ते गत्वा दूरमध्वानं लम्बमाने दिवाकरे वासञ्चक्रुर्मुनिगणाः शोणाकूले समाहिताः ते स्तङ्गते दिनकरे स्नात्वा हुतहुताशनाः विश्वामित्रं पुरस्कृत्य निषेदुरमितौजसः रामोऽपि सह सौमित्रिः मुनीं स्थानभिपूज्य च अग्रतो निशसादाथ विश्वामित्रस्य धीमतः अथ रामो महातेजा विश्वामित्रं तपोधनं पप्रच्छ मुनिशार्दूलं कौतूहलसमन्वितं भगवन् कोऽन्वयं देशः समृद्धवनशोभितः श्रोतुमिच्छामि भद्रन्ते वक्तुमर्हसि तत्त्वतः नोदितो रामवाक्येन कथयामास सुव्रतः तस्य देशस्य निखिलं ऋषिमध्ये महातपाः ॐ तत्सत्
इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 31 सर्गः। हरि ओम् तत्सत्। श्री सीतारामचन्द्रार्पणमस्तु। This time grace, we have completely done the second also. It was Apyagrama doing the third. So 20 in each chapter. Easily we should do 60, 70 verses. So we have done today, we had like 50 verses, but some 15 we can have in a more speed as well. And we'll continue, not next week, because it will be in Mahakumbh that time, the big day. So hopefully everything goes on well with your prayers. And the following Sunday, I'm still in the travel, but I don't know if I'll get a steady place that I can take. Otherwise, no class for 2 weeks, and it will be on the following. But I'll keep it posted. But anyways, next week it is not there. Any pronunciation doubts or anything, please send me a WhatsApp message. In our next session, we continue from the 32nd chapter and keeping a good speed. If our concentration is there, then we can pick it up. But if the mind is wandering or multitasking, then it takes time and then we have to repeat it. So in the class time, just before class time, 10-15 minutes, don't do anything, don't attend your mobile or anything, so that you will be available in the class. You will be available. The mind also has to come. Om Purnamadah Purnamidam Purnat Purnamudachyate Purnasya Purnamadaya Purnamevavashishyate. Om Shanti Shanti Shanti. Harihi Om. Shri Gurubhyo Namaha. Harihi Om. Shri Sita Ramachandrarpanamastu. Hari Om, everyone. Thank you for joining. And I'm Thank you. loving the speed. I hope you all are also enjoying the Ramayan chanting. And it's coming easy. Padmaji, you saw how easy it was for you to chant at this moment. Same thing, no, Anushka? You did it so well. So sometimes like that Mahabharata didn't happen, but this you did very well. Okay, thank you, everyone. Hari Om. Thank you. Thank you. Thank you. Hari Om ji, thank you very much. Actually, no, at that time, no, calls were coming. So, no, I was unable to hear your voice. I was unable to hear. I couldn't realize that there's a disturb. So I asked, what are you multitasking? Hari No, Om. I was just taking pen. That's all. I didn't do anything else. Okay. I started doing multitasking. I was not doing them. Means But it was distraction. So little I bit could see difficult. that the mind was here and there. So I could see that it is not there. That's why I don't know the phone is ringing. But that's why I asked that where are you in that sense. So I have to free this session, then only the daily Gita can start. Hari Om. Hari Om. Hari Om, ma'am.